नमो नमः। अद्य संस्कृतसप्ताहस्य तृतीयदिने भवतां सर्वेषामपि स्वागतं। चवैतुहि इत्यस्य फेस्बुक् आमुखपटले भवतां सर्वेषामपि पुनः पुनः स्वागतम् अहं मन्थनगाला करोमि। तथा च अद्य अस्माकं मध्ये केचन महान्तः विद्वांसः अत्र प्रस्तुताः वर्तन्ते। तेषाम् अहम् एकैकं स्वागतं करोमि। सर्वप्रथमतया आदरणीयाः रमेशमहोदयाः, ये राष्ट्रीयसंस्कृतसंस्थानस्य शिक्षाशास्त्रीविभागे प्राध्यापकाः वर्तन्ते, तान् निवेदयामि। महोदय, भवताम् अहं स्वागतं व्याहरामि। यतोहि उच्यते संस्कृतक्षेत्रे नाम यत्र कुत्रचिदपि प्रायः ये विद्वांसः मादृशः दृश्यन्ते, तेषां सर्वेषामपि गुरूणामपि एते गुरवः सन्ति। अतः हिन्द्यां यदि उच्यते चेत् तर्हि भवन्तः अस्माकं दादा गुरवः इति सन्ति। तर्हि भवतां वयम् अत्र स्वागतं कुर्मः। अनन्तरम् अस्माकं मध्ये नमामि महोदय। अनन्तरम् अस्माकं मध्ये वर्तन्ते मुम्बैप्रदेशस्य निवासी आदरणीय विघ्नेशमहोदयः। भवान् ज्योतिषविषये विद्यावारिधिम् अधुना करोति। अनन्तरम् अस्माकम् अधुना मात्र नामानि वदामि, सर्वे अपि स्वकीयं चलच्चित्रम् एकैकं कृत्वा आरभन्ताम्। अनन्तरम् आग्रातः वर्तते अभिषेकशर्मा महोदयः। अभिषेक महोदयः, स्वागतं भवतां। भवान् महान् साहित्यिकः। नमोस्तु। अनन्तरम् उदयपुरतः पुनः एका साहित्यिकी वर्तते, विपाशा जैन महोदया। तस्याः अपि अत्र स्वागतं कुर्मः। नमामि। अनन्तरं रष्यन् इति अस्ति, परन्तु प्रायः भारतीयः एव। तर्हि यः विदेशीयः अपि भूत्वा प्रायः संस्कृतं यथा वदति तथा वदति यथा अहमपि न वक्तुं शक्नोमि। अतः आन्द्रे महोदयः, दिल्ली निवासी आन्द्रे महोदयः, भवतामत्र स्वागतं कुर्मः। एकं वदामि भवतः सर्वान्, अयं महोदयः संस्कृतं तु जानाति एव, परन्तु चतुरङ्ग चेस् इत्यस्य महान् क्रीडकः अपि वर्तते। अतः अद्य वयं सर्वे अपि मिलित्वा अस्य समक्षे क्रीडिष्यामः। अनन्तरम् अस्माकं मध्ये वर्तते दीपज्योतिमहोदयः। अयं महोदयः बङ्गालनिवासी वर्तते, परन्तु अस्य अध्ययनं दक्षिणप्रदेशे केरलनगरे, केरल अस्ति वा खलु, आम्, केरलराज्ये अभवत्। तर्हि सौत् इण्डियन्, नार्त् इण्डियन् नाम उत्तरभारतीयाः, दक्षिणभारतीयाः, मध्यभारतीयाः, अहं स्वयं गुजरात् प्रदेशस्य अस्मि। अतः अद्य भारतस्य तथा विदेशस्य सर्वत्र अपि अनेके महान्तः विद्वांसः अत्र उपलब्धाः वर्तन्ते। तर्हि सर्वेषामपि अहम् अत्र स्वागतं व्याहरामि। आम् दीपज्योति महोदय, किमपि वदति वा भवान्? आम्, किञ्चित् संशोधनम् है यद् मम मातृभाषा वङ्गभाषा, परन्तु मातृभूमिः आसां राज्यं भवति। ओहो, अस्तु, आसाम राज्य। तर्हि नाम सर्वतः एव सर्वे आगताः। रमेशमहोदयानाम् अधुना कार्यमपि वर्तते। अद्य वयं सर्वेपि जनार्दन सुवेदी महोदयः, अयं महान् नैयायिकः अपि दक्षिणप्रदेशतः अस्माकं मध्ये विराजते। महोदय, भवतां म्यूट् अस्ति। वस्तुतः असौ नेपालीयः जनः। ओहो। नैयायिकः, वैयाकरणः, साहित्यिकः, ज्योतिषः, पुनः सर्वाः नाम आचार्याः, तर्हि सर्वे एव अत्र वर्तन्ते। महान् सौभाग्यं मम यत् अहम् अत्र सञ्चालनं करोमि। अचिरम् एव क्रीडां प्रारभामहे। क्रीडा वर्तते चतुरङ्गक्रीडा, चेस् इति। अस्तु, तर्हि तत्र के नियमाः सन्ति इति अहं वदामि। फार् द ओन्ली कामन् आडियन्स् तत्र किम् अस्ति अहम् एकैकं तत्र वक्ष्यामि। अत्र आन्द्रे महोदयः स महान् क्रीडकः वर्तते। अपि च महान् नास्मि, किञ्चित् अल्पज्ञः। उभयोः शास्त्रयोः संस्कृते चेस् चतुरङ्गक्रीडायामपि अल्पज्ञः अस्मि एव। ओ, एवं मा वदतु भो। आम्, तर्हि आदरणीयाः रमेशवर्याः, आन्द्रेवर्यः, तथा च विघ्नेशगणपाठिमहोदयः, एते त्रयः अपि एकस्मिन्नेव दले भविष्यन्ति। अनन्तरम् अभिषेकमहोदयः, अहं, दीपज्योतिः, विपाशा च, वयं
चत्वारः अपि एकस्मिन्नेव दले भविष्यामः। तर्हि यदा अधुना भवन्तः सर्वे अपि क्रीडां द्रष्टुं शक्नुवन्ति, इयं क्रीडा अचिरम् एव प्रारप्स्यते। तर्हि आन्द्रे महोदयम् अहं तत्र लिङ्क् प्रेषयामि, तर्हि एकवारं सः तत्र चयनं कुर्यात्। तर्हि अनन्तरं महोदय अस्माकं तत्र त्रयः स्मः न? तत्र कः अवयवः अस्ति, कः मस्तिष्कः अस्ति? आमाम्, अहं वदामि, अचिरमेव वदामि। प्रेषयतु तर्हि। जस्ट् अ मिनिट्, एकनिमेषं तिष्ठन्तु। चाट् मध्ये अहं लिङ्क् प्रेषयामि। तथा च अस्माकं दले जनार्दन महोदयः अपि क्रीडिष्यति, विस्मृतं मया। ओके, अर्थात् भवन्तः तु चत्वारः। अधुना धारां मा स्पृशन्तु यावत् आन्द्रेयः न स्पृशति। आन्द्रे महोदयेन स्पृष्टव्यं चाट् मध्ये। आम्, प्राप्तं खलु? ओके, तर्हि अत्र रमेशमहोदयान् अहं निवेदयामि एकवारं भवान् जानाति खलु क्रीडितुम् इति? न जानामि भो, तथापि अहम् एकवारम् अत्र पदार्थानां एकं क्षणं भवादृशान् सर्वशास्त्रकोविदान् नवपण्डितान् वीक्ष्य अत्रापि चतुरङ्गेऽपि योद्धॄन् भवतः सर्वान् दृष्ट्वा। महोदय, भवतां चलच्चित्रं प्रारभताम्। अच्छा, यतोहि अत्र सर्वे भवन्तं द्रष्टुकामाः वर्तन्ते। न, भवतः सर्वान् अपि यूनः दृष्ट्वा, तत्रापि युवानः भवन्तः संस्कृतशास्त्रेषु पारं गन्तुम् ईहमानाः मध्ये समुद्रं लसन्ति। अहं तु तीरे अस्मि, तत्रापि उत्तरतीरे अस्मि। क्रीडायाम् अस्याम् अनभिज्ञः अस्मि। तथापि नास्ति चिन्ता। अद्य अस्माकं सर्वमपि प्रयोजनं मनोरञ्जनं, संस्कृतभाषायाः प्रचारश्च वर्तते। परञ्च भवतां दले आन्द्रेयः वर्तते, स अस्मान् सर्वान् अपि पराजयति, अतः चिन्ता एव नास्ति। अस्तु समीचीनं। तादृशः नेता भवति चेत् अनुयायिनां का चिन्ता? किञ्चित् भिन्नाः सन्ति न महोदय? भवती अज्ञाते सत्यपि वन साइडेड मैच अस्ति अत्र। नियमान् स्पष्टयतु एकवारं। कथं कश्चन वदति, कश्चन स्वयमेव चालयति। आमाम्, अहं वदामि। परन्तु केन रूपेण चालः भवेत् इति तु न ज्ञायते, अतः क्लेशः। अहं वदामि। सर्वप्रथमम् अधुना अहमत्र पदार्थानां सूचनं करोमि। किञ्चित् एकः सन्देशः प्रेषितः मया। विपाशा, भवती स्क्रीन् शेर् अपि कर्तुं शक्नोति अधुना। लिङ्क् अस्ति चाट् मध्ये। आम्, तत् कुर्मः। अधुना वयं लिङ्क् स्पर्श कुर्मः। लिङ्क् अपि भवतु अथवा स्क्रीन् शेर् अपि भवतु, नास्ति चिन्ता। सर्वे द्रष्टुं शक्नुवन्ति वा क्रीडाम्? आम्। अस्तु, रमेश महोदयः, भवन्तः द्रष्टुं शक्नुवन्ति वा क्रीडाम्? अहं स्क्रीन् शेर् करिष्यते चेत् वरम्। 15 निमेषाः दत्ताः। अहं ट्राई करोमि स्क्रीन् शेर्। कतः द्रष्टव्यम्? लिङ्क् अस्ति खलु चाट् मध्ये। आदौ 15 निमेषाः, अपि च प्रतिचालं पुनः 10 निमेषाणां वर्धनं 10 क्षणाः दीयन्ते प्रतिचालम्। तर्हि यावत्पर्यन्तं स्क्रीन् शेर् भवति दर्शकानां कृते, दिस इज अ पॉन, इसको हम हिंदी में पॉन बोलते, तदेव अत्र सैनिकः इति उच्यते संस्कृते। आंग्ले वयं पॉन इति। हिंदीयां तु प्यादा एव प्रायः। हिंदी में रानी जिसको कहते हैं, अयम् अत्र मन्त्री इति उच्यते। अनन्तरम् अत्र नृपः वर्तते सर्वतः मध्ये। अनन्तरम्
अयं गजः वर्तते, हाथी एलिफेण्ट् इति। अनन्तरम् अयम् अश्वः वर्तते। अयं पदार्थः उष्ट्रः इति उच्यते। तर्हि सैनिकः, गजः, अश्वः, उष्ट्रः, मन्त्री, नृपः, तर्हि एते सर्वे पदार्थाः अत्र वर्तन्ते। तर्हि तैः साकं यः कश्चिदपि, अस्तु विघ्नेशेन गतं वा? अस्तु, यः कश्चिदपि यः कश्चिदपि अपरस्य दलस्य नृपं पराजयति सः एव विजेता इति उच्येत। अस्तु, अधुना अत्र अहं नियमान् वदामि, तावद् एकक्षणं तिष्ठतु। अत्र OBS उपरि अहं तत्र किमपि कर्तव्यमस्ति मया। रेकॉर्ड जायते वा? हा, रेकॉर्डिंग चलति। अवश्यम् अवश्यम्। अतः तावद् एकक्षणं तिष्ठन्तु सर्वे। मया शेयर अपि कृतम् अस्ति। ये दृश्यते अत्र मीटिंग मध्ये एव द्रष्टुम् इच्छन्ति ते अत्र द्रष्टुं शक्नुवन्ति। अस्तु, रमेशवर्यः द्रष्टुं शक्नुवन्ति वा? अहं तत्र गतवान्, लिङ्क् मध्ये गतवान्, पश्यन् अस्मि। तदपि सम्यक् अस्ति महोदय। अस्तु अस्तु अस्तु, तर्हि तदेव खलु द डच् म्यान्? आमामामां, तदेव अस्ति, तदेव अस्ति। अवश्यम् अवश्यम्। तत् आन्द्रेयस्य अविधा अस्ति महोदयः। अस्तु, डच्म्यान् इति। ओ साधु साधु। भाषा पंचकं जानाति प्रायः। ओ इतोपि अधिकं प्रायः, यतः यूक्रेन्तः मूलतः अस्ति, पुनः रशियातः अपि अस्ति, जर्मन् अपि जानाति। अधुना विद्यावारिधौ अपि तस्य विषयः संस्कृत व्याकरणं, रूस् व्याकरणम् इति अस्ति। अहम् एनं राष्ट्रीय संस्कृत संस्थाने यदा अहं मुक्तस्वाध्यायपीठस्य डैरेक्टर् आसम् तदानीम् एषः आगतवान्। अवश्यम् अवश्यम्। बहु सुन्दरम्। असौ तत्रैव पठति मुख्यतया। असत्यं तदानीं। तर्हि अहम् एकवारं नियमान् वदामि। अत्र एवमस्ति, अहं, विपाशा, दीपज्योतिः, अभिषेकश्च, वयं चत्वारः एकस्मिन्नेव दले। पुनः विघ्नेशः, आचार्य रमेशवर्याः, आन्द्रेयः एकस्मिन् दले सन्ति। अधुना हैंड एंड ब्रेन इति उच्यते। तर्हि दले, अस्माकं दले हस्तद्वयं वर्तते। अहं विपाशा च आवां हस्तद्वयं स्वः। अनन्तरं दीपज्योतिवर्यः, अभिषेकवर्यः च आवयोः मस्तिष्कौ स्तः। तर्हि यथा तैः निर्दिश्यते तथा अस्माभिः चालनीयम्। द्वितीयः नियमः, मस्तिष्कः मात्र पदार्थस्य नाम वदति, स्थानं न वदति। फॉर एग्जाम्पल यथा उष्ट्रः एतावदेव। तर्हि उष्ट्रः कुत्रचिदपि हस्तः चालयति। कः उष्ट्रः कुत्र चालनीयम् इति मात्र पदार्थस्य नाम वक्तव्यं, सः पदार्थः एव चाल्यते। अस्तु, तर्हि एकवारम् अहं हस्तः, एकवारं विपाशा हस्तः, मम मस्तिष्कः अभिषेकः, अनन्तरं विपाशायाः मस्तिष्कः दीपज्योतिः। तर्हि एकवारम् अहं चलिष्यामि शुक्लपक्षतः, एकवारं विपाशा चलिष्यति शुक्लपक्षतः। तत्र सर्वथा हस्तः आन्द्रेयः कृष्णस्य कृते, मस्तिष्कः एकवारं रमेशवर्यः, एकवारं विघ्नेशवर्यः। एकवारं प्रारब्धे सति सर्वम् एव ज्ञास्यते, अतः चिन्ता मास्तु। सो अस्तु, प्रारभामहे। सर्वप्रथमतः प्रारभन्ताम्। अभिषेक महोदयः मम मस्तिष्कः, अतः पदार्थं वदतु। सैनिकं चालयतु। अस्तु, सैनिकं चालयामि। आम्, रमेश महोदयाः निवेद्यन्ते, एकं पदार्थं वदतु, सः पदार्थः चालिष्यते। गजः। गजः अधुना न बहिरागन्तुं। गजः इदानीं चालयितुं न शक्यते महोदय, तस्मै अवकाशः नास्ति। अश्वः एव इतः ततः कदापि गन्तुम् अर्हति।
अश्वः वा सैनिकः वा सैनिकः वा सैनिक वदतु। कथं कथं तत् कृते सति चलति वा? न भवन्तः चालयितुं न शक्नुवन्ति। एकम् इति वदतु विभागे सैनिकः सैनिकः E3 इति अस्तु न वक्तव्यं न अहं हस्तः नास्मि अहं हस्तः अस्मि परन्तु अहं चालितुं न शक्नोमि आम् E3 विघ्नेश महोदयः आन्द्रेयम् एकवारं सूचयतु पदार्थम् अश्वः रमेश महोदयानां कृते एकं निवेदनं कर्तुम् इच्छामि यदा किमपि न ज्ञायते तदा सैनिकः इति उच्यताम् अस्तु यतः अष्टौ सन्ति अतः बहु अवकाशः वर्तते अस्तु सैनिकं चालयति। महोदय चेक्मेट् संस्कृतेन किं वक्तव्यं नृपनाशः नृपनाश नृपनाशशङ्का अतः नृपनाशः एव मेट् अस्ति अस्तु चेक् इति अस्ति चेक् इति नृपनाशशङ्का नृपनाशाशङ्का अस्तु महोदयस्य चालः अस्ति अधुना अश्वः ओ भवान् जानाति भो भवन्तः जानन्ति नैव तथैव दीपज्योतिः सैनिकः C5 अस्तु ये न जानन्ति प्रायः एतत् B फैल् अस्ति अस्तु C5 नहीं B फैल् अस्ति एतद् A B C एवम् अत्र चेस् मध्ये भवति अतः C इति उक्तं C5 इति आम् C5 अस्तु विघ्नेशः अश्वः अश्वमेव अश्वस्य कार्यमस्ति विघ्नेशाय अश्वः रोचते वर्धनं तर्हि न भविष्यति यदि केवलम् अश्वेन चाल आमां श्रुतं भवेत् आम् सैनिकं पुनः कुत्र चालयामि महोदय एक विशिष्ट जिज्ञासा अपि अस्ति कास्लिङ्ग् कथं वक्तव्यं यदा कास्लिङ्ग् कर्तव्यं तदा नृपः इत्येव वक्तव्यः नृपः एव नृपः आम् महोदयस्य चालः अस्ति अधुना इदानीं सैनिकः भवन्तः अन्तिमवारं कदा क्रीडितवन्तः अरे अधिकवर्षेभ्यः पूर्वं हो सम्यक् तथापि महोदयः दक्षिणभारतीयाः जनाः शतरञ्ज क्रीडायां पारङ्गताः जन्मनः एव भवन्ति इति काचित् अरे अहं राजस्थानम् आगत्य दाक्षिणात्यं त्यक्तवान् विपाशा अश्वः इति उक्तम् अहं चिन्तयामि दक्षिणभारतीयाः तु विश्वनाथानन्दः महोदयः अस्ति अवश्यं स्वीकृत्य एव वदामि महोदयान् कृपया जी विदित गुजराती इति गुजराती अपि न सः नासिकतः अस्ति प्रायः महाराष्ट्रीयः अस्ति सः महाराष्ट्रीयः चालयतु C3 इति G3 आम् C3 G3 तु जातम् G3 न चालयितुं न G3 इति स्थानमेव नास्ति अवकाशः एव नास्ति विभासा F3 क्षम्यताम् F3 न तु G3 G नाइट F3 ओहो अश्वः विघ्नेश सैनिकः पेंटला हरिकृष्ण सम्यक्। सः तेलुगु अस्ति सोऽपि दक्षिणभारतीयः प्रायः कश्चन बङ्गोऽपि अस्ति सौरभ गाङ्गुली सौरभ न कश्चित् गाङ्गुली अपि गाङ्गुली अस्ति गाङ्गुली अस्ति एकः क्रीडकः अपि अस्ति अधिबान् बस्करन् महोदय अरे सः चेन्नैतः अस्ति खलु सर्वेपि प्रायः दक्षिणभारतीयाः एव मां स्मृतवन्तः सर्वे एकः लघु बालकः स्मरामि परन्तु बहु सम्यक् क्रीडति लघु बालकः इदानीं अहं भारतीयः अहमपि इदानीं दक्षिणभारते एव अस्मि अभिषेक महोदयः भवतः चालः अस्ति अस्तु अस्तु चिन्तयामि चिन्तयामि दक्षिणभारते स्थित्वा किञ्चित् दक्षिणभारतस्य भोजनं करोतु आन्द्रे महोदयः दक्षिणे गतवान् वा कदापि
आम्, उष्ट्रं अवश्यम्। चालयतु, उष्ट्रं। अस्मिन् वर्षे एव मन्थनः उष्ट्रं गतवान्। अस्मिन् वर्षे तिरुवन्नमलाई नगरं गत्वा तत्र मन्दिरं दृष्टवान्। ओ भवान् एव अस्मै चालितवान् अन्द्रेयाय तत्र नृपः नृपः। केस्लिङ्ग् करोतु। कैस्लिङ्ग्, आम्। एतत् कैस्लिङ्ग् इति उच्यते। आम्। हम्म। मह्यं तु बेङ्गलूरु नगरम् अतीव रोचते। ओ गुरवः गुरवः उष्ट्रं न इदानीं भवतां पर्यायः भवन्तः वदन्तु। कथं न गन्तुं शक्यते। अवश्यम्। इतोपि महोदयान् किञ्चित् वक्तुकामः। असौ आन्द्रेयः यः अस्ति अस्माकं सुहृत्, अस्मै दक्षिणभारतीयं भोजनं बहु रोचते। दीपः अस्तु यत्र कुत्रापि असौ वसति भारते, तत्र इच्छति यत् अत्रैव दक्षिणभारतीयं भोजनं मह्यम् आगच्छेत्। ओ अतः बेङ्गलूरु स्थित्वा अहं प्रतिदिनं अरे तादृशं भोजनं करोमि। यदा जयपुरम् आगच्छति मम गृहम् आगच्छति। पर्यायः दीपस्य न तव अस्ति मम अस्ति मया एव उक्तं। न मम अस्ति मम अस्तु अस्तु मम अस्ति। अश्वं चालयतु, अश्वं चालयतु। अस्तु। ओदनमपि रोचते वा दक्षिणभारतीयम्? ओदनमपि रोचते, परन्तु तस्य अपेक्षया दोसं रोचते मया। आन्द्रेय नृपः आम्, नृपः। दीपः सैनिकः सैनिकः। आमामामां चिन्तयामि। मया दक्षिणभारतेऽपि मन्दिराणि सुन्दराणि सन्ति इति मम चिन्तनम्। ओ आम्, अवश्यं। दक्षिणभारते जयपुर। आचार्याः सैनिकः आचार्याः तमेव नियमम् अनुसरन्ति। मम उक्तिं स्मृतवन्तः इति मन्ये। इदानीं विपाशयाः आक्रमणं भवेत् इति चिन्तयामि। मम क्रमः अस्ति वक्ताम्। यः न जानाति सः अन्धानुकरणमेव करोति। आचार्य भवतां सैनिकं चालयतु, मन्थनः सैनिकं चालयतु। सैनिकं वा? अधुना प्रायः बिभेमि। कस्मात्? सैनिकचालनात् दोषात्? न दोषः तु न भवति चिन्ता। आचार्यः, अहम् एकां स्मृतिम् अत्र उपस्थापयितुम् इच्छामि तद्विषयिणीं। यदा अहं जयपुरम् आगमं तदानीं मम चिन्तनं तावत् अस्ति यत् महोदयाः प्रायः उत्तरभारतीया एव सन्ति। नाम्ना तत्र मम तावत् ज्ञप्तिः नास्ति। परं यदा तिरुपतिनगरे अखिलभारतीयशास्त्रीस्पर्धा जाता, तत्र भवन्तः दक्षिणभारतीये परिधाने मया दृष्टाः। अच्छा। दक्षिणभारतीयाः परिधानं धरन्ति, तस्मिन् परिधाने भवन्तः दृष्टाः। तत्र एकदं प्राथम्येन मम ज्ञानं जातं यत् तदीयैव सन्ति। भो अभिषेक महोदयः, दर्शकेषु केचन जनाः सरलं संस्कृतम् अपेक्षन्ते नाम। मन्त्री कदाचित् विदुषां सहजतया एव तत्र गाढं संस्कृतं मुखाद् वहति। किम् इच्छति मन्त्रिणा? अहं चिन्तयामि। मन्त्री इति उक्तं खलु? आम्, तेन मन्त्री इति उक्तम्। अहं चिन्तयामि कुत्र स्थापनीयम्। अरे यतोहि तत्र सः उष्ट्रः अस्ति न, तस्मात् अरे कारणात् अहं जानामि, परन्तु किञ्चित् यतोहि अस्माकम् अश्वः अनन्तरं नाम चलितुं न शक्नोति यावदयम् अश्वः। अरे अहं जानामि भो, C2 करोतु। किं कर्तुं शक्यते? C2 करोतु, तया उक्तम्। मया उक्तं यत् C2 करोतु। C2 कथं? ओ अस्तु, आमाम्। C2 भो, श्रवणसामर्थ्यं कथं क्षीयते? क्षम्ये, अहं क्षम्ये। इदानीं महोदयानं
शालाः विद्यते। अस्तु तर्हि तत्र सीटु ममापि अस्ति खलु तत्र? न तत्र भवतः पदार्थः वक्तव्यः, कः चालनीयः इति। भवानपि अच्छा। मन्त्री इति वदतु। अच्छा अस्तु। न तथा न, यथेष्टं भवद्भिः। इत्युक्ते भवत्सु नाम ग्रहणं करणीयं वा? अवश्यं योद्धुः। तथा अस्माकं नेता एव, मम गणस्य नेता। नेता नाम नृपः, मन्त्री वा? आन्द्रेय प्रायः। आन्द्रेय। अहं तु सः तु महोदय हस्तः एव अस्ति। अस्तु, एकं भवान् अस्ति। यतोहि मम विचारयितुं न शक्नोति। मम सञ्चालनमस्ति, अतः अहं एकं नवीनं विषयं सूचयामि। वारद्वयं तत्र सौकर्यं भवितुं शक्नोति आन्द्रे महोदयस्य। इदानीम् अपेक्षा नास्ति। इदानीम् अपेक्षा नास्ति, यदा युद्धः प्रारभेत तदा अपेक्षा भवति। अस्तु, इदानीं दीपक वा कोऽपि? आचार्याः तत्र मुद्रायाः नामग्रहणं कर्तव्यं भवद्भिः कस्याचित् पदार्थस्य वक्तव्यं। पदार्थस्य अवश्यं योद्धुः न योद्धुः। अधुना तु गजः अपि सक्रियः वर्तते, उष्ट्रः अपि अस्ति, पदातिः अपि अस्ति। किमपि वक्तुं शक्नोति भवान्। अहं वदामि यत् सर्वे सैनिकः महोदयेन उक्तम्। अभिषेकस्य पर्यायः अस्ति। एतत् इदानीं यूट्यूब् लैव् चलति न वा? इदानीं न चलति, इदानीं केवलं रेकॉर्ड भवति। ओहो, सैनिकं चालयतु, सैनिकं। मन्थनः। तिष्ठतु, अहम् आगच्छामि। तत्र चार्जिङ्ग् नास्ति खलु, तस्मात्। ममापि चार्जिङ्ग् नास्ति, अहं स्थापयन्नेव क्रीडामि। ओहो, अद्य महोदयस्य प्रथमप्रयासः, प्रायः अग्रिमे प्रयासे महोदयः एव हस्तः भविष्यति। इतोपि बहुवारं बहुपर्यायः भवेत्। प्रायः एतस्य प्रेरणा एवम् आगता यत् लाक्डौन् मध्ये अनेके चतुरङ्ग क्रीडकाः सन्ति, ये यूट्यूब् मध्ये लैव् स्ट्रीमिङ्ग् कुर्वन्ति। पुनश्च तेषां यत् स्ट्रीमिङ्ग् भवति तत् बहु प्रायः रुचिकरः भवति, अस्मभ्यं बहु रोचते। तत्र अनेके विदूषकाः नाम कॉमेडियन्स् अपि आगत्य कमेण्ट्री कुर्वन्ति। सैनिकं चालयतु, तेभ्यः एव अस्माकं प्रेरणा गृहीता यत् इत्यपि कर्तुं शक्यते। अस्तु तर्हि आचार्याः, अहम् अधुना तु स्वीकरोमि। अहं विदूषकत्वं निर्वहामि। विघ्नेश, केन हन्तव्यं तदेव चिन्तयामि। अस्तु, अहं वारद्वयं वक्तुं शक्नोमि। न अहं वदामि। अश्वः सम्यक्, एतत् तत्र जानीतः, महोदयः अपि जानाति, विघ्नेशः अपि जानाति। सैनिकः वा? सैनिकः। ओ, अस्माकं समयः गच्छति भो। A5 मन्थनः A5। कदाचित् अहं हस्तं यदि भवितुम् इच्छामि चेत् मम हस्तभवनं सुकरं वा? आमाम्, अस्तु तर्हि आक्रमणं जातं। यदा निमेषत्रयम् अवशिष्यते तदा अहं मस्तिष्कः भविष्यामि, अभिषेक महोदयः हस्तः। इदानीम् आक्रमणं जातम्। ध्यानेन पश्यन्तु महोदय, आचार्याः। कश्चित् तत्र भवन्तं प्रहर्तु कामः। अहं सुलभः हर्तुं। ह्यः तु अहं पराजयः आसम्, इदानीं तु अनायासेन कर्तुं शक्नोमि।
यतोहि सैनिकः यदा प्रहारं करोति तदा तिर्यक्दृष्ट्या सः प्रहारं कर्तुम् अर्हति। तिर्यक्गत्या वा? अर्हत्येव नाम तिर्यक्दृष्ट्यैव। अश्वः सैनिकात् बिभेति इदानीम्। भवान् उपदिशति स्वमस्तिष्कान्। अयमासीत् अस्माकं पञ्चमी विभक्तेः पाठः। भीत्रार्थानां भयहेतुः आरानर्थानमीप्सितः अन्तर्धौ येन दर्शनमिच्छति। सम्यक् सम्यक्। तानि सूत्राणि इदानीं कण्ठस्थं करोमि, यतोहि मम तु शोधविषयाः तु कारकसम्बन्धितः अस्ति। भयः अस्ति महोदय, अस्माभिः यत् चलितं तेन कश्चित् किञ्चित् भयम् अस्ति भवतां कृते, तत् पश्यतु। यत् बिभेति सः पदार्थः अपाकर्तव्यः। तस्मात् स्थानात् नाम दूरीकर्तुं शक्नोति भवान्। अस्माकम् एकः पदार्थः भवतां पदार्थं पश्यति, अधुना प्रहर्तुं पश्यति। भोक्तुं पश्यति इति ग्रामीणभाषायां भोक्तुं। उष्ट्रं पश्यति वा भवतां? न, अश्वम् आचार्य। अस्माकं सैनिकः, भवतां सैनिकः अस्माकम् अश्वं पश्यति। अवश्यम्। भोक्तुकामः अस्ति भवदीयम् अश्वम्। धन्योऽस्ति स सैनिकः। अयं सैनिकः राक्षसः इव अस्ति। धवलवर्णः अयं सैनिकः राक्षसं खादितुम् आगतः। पश्यतु, धवलस्य नैर्मल्यं नाशितम्। अवश्यम्। अस्तु, इदानीं किं कर्तुं शक्नुमः? तत्र उपायं कर्तुं शक्यते। पुनः प्रतिगमनं कर्तुं शक्यते। अस्तु, नाम वक्तव्यं केवलं तस्यैव पदार्थस्य नाम यदि भवान् वक्ष्यति तदा C4 तत्र समीचीनं स्थानमस्ति। तस्य कृते एक्स्ट्रीम्लि सेंट्रलाइज्ड इति मध्ये आगतः अश्वः सुरक्षितः अस्ति, यतोहि तत्र D5 सैनिकः। अस्माकं कृते भयमपि उत्पादयति। चाणक्येन उक्तमस्ति यत् अश्वाः यस्य जयस्तस्य। अतः अश्वः संरक्षणीयः। इतोपि एकां विनोदवार्तामहं श्रावयामि। महोदयाः तावत् स्वकीयम् अश्वं रक्षयन्तु। महोदय, भवान् यदि अश्वं वदति तर्हि सः अश्वं भवान् रक्षतु इति नोक्तवान्, रक्षयन्तु इति उक्तवान्। अतः सहायकः कश्चित् स्यात्। अवश्यम्। वयं अस्माभिः साहाय्यं तत्र क्रियते एव। क्रियताम्। इदानीम् अहं न किञ्चित् अवबुद्धवान्। यदि अश्वः उच्यते चेत् सः तस्मात् स्थानात् दूरीकरिष्यते। अतः अश्वः इति वदतु। अश्वः अत्रैव गन्तव्यम्। अहमपि तदेव चिन्तयन् आसम्। अत्र अस्य क्रमः इदानीं वक्तुं मम खलु? नहीं, A5 इति भवती उक्तवती। अभिषेकस्य मम अस्ति। अस्तु, सैनिकं चालयतु। सैनिकम्। ओ भो, पुनः सैनिकमेव वदति। भवान् मदिष्टं सैनिकं न चालयति, यतः मुहुः वदामि। आचार्यः अवश्यं कियान् कालः त्वया यापितः? आक्रमणं पश्यतु। उष्ट्रः अत्रैव। अरे दीपज्योतिः H3 इति कर्तव्यं भो, H3, यतोहि भवान् महान् क्रीडकः। हानिं स्वीकृत्य अपि अनन्तरं भवान् पुनः उत्थापयितुं समर्थः आत्मानं। कृपया F3 करोतु। F3 कृतम्। अस्तु,
भवताम् उष्ट्रः गतः, अस्माकम् अश्वः गतः। अश्वः आचार्यः इदानीं भवतां पर्यायः। अश्वाजस्य जयस्तस्य इत्यस्ति, अस्माकमेव अश्वः अस्ति। आचार्य भवतः चलः इदानीं स्यात्। ओहो, तर्हि अत्र एकवारं सैनिकम् सैनिकं सम्यक् अत्रैव अस्ति। गन्तुं दीपः अस्माकं मम अस्ति क्रमः। अभिषेकस्य अभिषेकस्य अस्ति, दीपज्योतिः नास्ति। तदेव उष्ट्रं दीपः चालयतु, अस्माकं उष्ट्रं चालयतु। प्रकाशयतु। अयम् आचार्यः। अश्वः बलवान् अस्ति। ओ उष्ट्रः इति उक्तः खलु? अवश्यम् आमाम्। अवश्यम्। उष्ट्रः अधुना आचार्यः, इतोपि एका तत्र स्मृतिरस्ति भवदीया। यदा मम संस्कृतसम्भाषणं तावत् न आसीत्, यदा अहं शास्त्रिकक्षायाम् आसम्, तदा भवन्तः पाठयन्ति स्म तत्र शिक्षाशास्त्रिणं। तत्र सभागारे अहं च तत्र गतवान्। तत्र भवद्भिः अहं पृष्टः, भो किमर्थम् आगतः? भवतां क्रमः अस्ति, भवतां अतः विघ्नेश अहं चिन्तयामि। विघ्नेशस्य पर्यायः अस्ति। अस्तु, आचार्यैः मयि पृष्टे सति यद् भो किमर्थम् आगतः रे, आचार्यः तथा वदन्ति, रे किमर्थम् आगतः? अहं तत्र भीतः सञ्जातः। किं गजः। एतेषां तावती कीर्तिरपि अस्ति, ते सर्वदा संस्कृतमेव अनुसरन्ति, कथमहम् अत्र व्यवहर्तुं शक्नोमि? मया उक्तम् आम् इत्येकः एव शब्दः तदानीं ज्ञातः। दीपः अहं तत्र अभिप्रायम् अनवगच्छन्नपि एकमेव शब्दं तत्र उच्चारयन् आसम्, आम् इति। आम्, बहुधा उक्तं। तत्र सर्वेपि शिक्षाशास्त्रिणः सन्ति स्म। एकवारं तत्र प्रतियोगिता आसीत्, प्रतियोगिता। अश्वः तर्हि एकः बालकः उत्तरं दातुम् उत्थितवान्। तदा महोदयैः उक्तं तिष्ठतु। तर्हि सः प्रायः आसन्नवान्, सः बालकः स्थाने। तरी पुनः उक्तम, यदि रास्ते पे जाते हो कोई बोलता है तिष्ठतु, तरी बैठ जाओगे। बैठ जाते हो। मया अश्वः चालनीयः, अहं न जानामि दीपज्योतेः इच्छा का अस्ति, अतः क्षम्यतां यदि अहं असाधु वदामि। भवत्यै A5 रोचते इति श्रुतं मया, यतोहि भवती सर्वदा A1 इति साहाय्यं न आचरणीयम्। A4 अहं चिन्तयामि, प्रायः A4 करोतु। अरे मम साहाय्यं किं स्यात्? तत्र दुर्भाग्यमेव स्यात् मम साहाय्येन। आचार्यस्य विषये अहमपि वदामि, सः आचार्यः मम पितुरपि गुरुः अस्ति। अतः अहं तु अधिकतमं बिभेमि। यदा किञ्चिदपि अहं तत्र महाविद्यालये पश्यामि। सम्प्रति भवद्भ्यः अहं बिभेमि। अस्माकं तत्र बदला स्वीक्रियते भवद्भिः। सत्यम्, इदानीं पश्यतु, अस्माकं भयम् आसीत्, इदानीम् अस्मद्विषयकं भवतां भयम् अस्ति। चतुरङ्गे मां योजितवान् मन्थनः, एवमेव अस्ति। मम अङ्गानि प्रायः अहं गुरुदक्षिणारूपेण पराजयिष्यामि। महोदय, तर्हि इदानीं कृपया वदतु। कलियुग शिष्यः। महोदयस्य क्रमः खलु? सत्यम्। एतद् कोणे किमस्ति, तस्य नाम किम् उच्यते? गजः। अस्तु, एकैकवारं सर्वान् पदार्थान् चालयतु महोदय। अश्वं चालयतु, अश्वं। पश्यतु, मन्थनः अश्वाय अतीव सुकरं स्थानम् इदानीम् अस्ति। भवान् तत्र स्थापयतु, यदि न स्थापयिष्यति चेत् मम कोपभाग् भविष्यति। अस्तु, सम्यक् अस्ति खलु? सम्यक्। विघ्नेश, सैनिकान् पश्यतु एकवारं सम्यक्। अतः सैनिकं वदतु विघ्नेशः। सैनिकान् दृष्ट्वा तावान् मूर्खः नास्मि। A6 पश्यतु एकवारं।
तावान् नास्ति परं मूर्खत्वम् अस्मिन् राजते। तत्तु अस्ति। अरे नो नाम सम्यक् सम्यक्। भवान् एव अत्र एकः नाम अस्मासु यः काव्यरचनायां स्थानं लब्धवान् प्रायः अन्यः गजः। कश्चिदपि काव्यरचनायां स्थानं गजः उक्तः तेन। पुनः तत्र ओ अस्वम् अस्तु सम्यक् क्षम्यतां मम क्रमः नास्ति। दीपज्योतिः भवतः क्रमः। मया उक्तं दीपज्योतिः प्रायः यदि श्रुतं भवता। न अहं अस्तु तर्हि सर्वे त्वरया अधुना पदार्थं वदतु यतोहि यस्य समयः समाप्तिं गच्छति सः अपि पराजयं स्वीकरिष्यति। महोदयाः यदि एकः निमेषः अवशिष्टः भवेत् तर्हि अहं स्वयमेव अपि क्रीडिष्यामि। रेटेड् अस्ति वा एतत्? न रेटेड् तु नास्ति। तर्हि कथं? यतोहि भवान् तु दीपज्योतिः भो किं चिन्तयति? अस्तु चिन्ता मास्तु। गजः अत्र अस्ति खलु? गजः वा? ओ त्वरया वद। आमां गजः। कथं गजः? चालयतु प्रायः ईवन् एफ् गजः ईवन् मध्ये। अस्तु आचार्य विघ्नेशस्य आचार्याणां क्रमः। आचार्य सैनिकः सैनिकः अस्तु तथैव। अश्वं चालयतु अश्वं झटिति अश्वं चालयतु। भो कुत्र? एतत्तु निष्प्रयोजनमस्ति निष्प्रयोजनं। जानामि मन्त्री कदाचित् फाग् इति भवति खलु मन्त्री अस्ति। भवत् मस्तिष्काः तावन्तः प्रौढाः न सन्ति इति अस्माकम् अभिज्ञानमस्ति। दीपः मन्त्री उक्तम् अतः दीपः मन्त्री उक्तः अश्वः पुनः आनयतु। अस्तु मया पूर्वम् उक्तं यत् अयं चालः निष्प्रयोजनः अस्ति। कदाचित् भ्रमजनकमपि किञ्चित् आचर्यते अस्माभिः येन भ्रमः स्यात् परपक्षिणः। विघ्नेश जम्मू कश्मीर न इदानीम् आचार्याः एतद् सैनिकस्य पार्श्वे किमस्ति तस्य नाम किमस्ति? अश्वः मन्त्री उपरि यः प्लस् अस्ति तस्मै अपि किमपि प्रयोजनं नास्ति। उष्ट्रः अस्ति गतः। वयमपि परपक्षीन् किं भ्रामयितुं शक्नुमः। उष्ट्रं भवानपि उष्ट्रं चालयतु। अरे अस्माकं चालः अस्ति दीपज्योतिः भवान् वदतु। नहीं अश्वः आनीतः पुनः। किं भवती न स्मरति? अयि भो मदिष्टं स्थानमासीत्। ओ मदिष्टमपि आसीत् सः अश्वः तस्मात् F1 करिष्यामि। अपाकरणीयः। आमां सः अश्वः अवश्यं चिन्ताजनकः। विघ्नेश यदि न जानाति तर्हि नृपः एव वदतु। अस्तु नृपः। साक्षात् साहाय्यं करोति। वारद्वयं साहाय्यं कृतं भवत्। उष्ट्रः वा? F1 सम्यक् विभाषा सम्यक्। आचार्याः ध्यानेन। ओहो तत्र महती समस्या नास्त्येव। ते हन्तुकामाः सन्ति आचार्याः। तथापि किमर्थं ध्येयति आचार्यान्? सैनिक लॉस भविष्यति। तथा चिन्ताकरं नास्ति तत्। मन्त्री न भवति वा अत्र? नृपः अश्वम् उष्णम् अश्वः उक्तः। वस्तुन्यवस्त्वारूपो अध्यारोपः जातः मयि। भो विघ्नेश सावधानेन पश्यतु। अश्वः सम्यक्।
समयेन एव जेतुं शक्नुमः त्वरया उच्यताम् अश्वः हा तत्रैव इदानीं किञ्चित् अरे चलति विपाशा वदेत् पुनः करोतु अस्तु सम्यक् अधुना अहं मस्तिष्कः अभिषेक महोदयः हस्तः सम्यक् आम् आचार्यम् विघ्नेशस्य अस्ति आचार्याणाम् ओहो विघ्नेशस्य इदानीं न विघ्नेशः तु उक्तवान् मया पूर्वम् उक्तम् आचार्याणाम् सैनिकः सैनिकः माम् अनुसरन्ति सत्यमेव अस्तु वदतु मन्थनः अश्वः A6 चालयतु A6 ओहो विघ्नेश तत्र स्क्रीन् न दृश्यते मया नाम भवता अश्वः चालितः किन्तु अचलितः एव दृश्यते विपाशायाः अस्ति वा न मन्थनः मम नेट्वर्क् आगता मम नेट्वर्क् मध्ये मन्त्रिणं पश्यतु न मया तु 521 इत्येव समयोऽपि दृश्यते अस्तु परिवर्तितम् अधुना एवं करोतु चाट् मध्ये तत्र लिङ्क् प्रेषयामि एवं मन्थन बहूनां फोन् आगच्छति किं करवाणि समयः न्यूनः इदानीं जातः महोदय शीघ्रमेव समापयिष्य अहं पुनः रीजॉइन करोमि एकवारम् आम् दृश्यते अधुना मया। आमां भवान् विघ्नेश भवान् वदतु हा मन्त्री एव मन्त्री एव दृष्टः सोऽपि मया दीपः वदतु आम् अश्वः अहं तावत् चालयामि यावद् विपाशा आगच्छति महोदयानं महोदय उष्ट्रं तत्र नयतु उष्ट्रं आचार्यः चालयिष्यामि अस्माकं मन्त्री इदानीं भवान् साक्षात् चलतु अन्द्रेयः भवान् एव क्रीडकः भवतु अस्तु विघ्नेशस्य सहायेन अहम् आगता भो अस्तु अहं वदामि गजः अभिषेक महोदय अवश्यम् श्रुतं तर्हि मम इदानीं किं करणीयं कः मस्तिष्कः इदानीं यदा 15 क्षणाः अवशिष्यन्ते तदा भवान् स्वयं क्रीडतु अस्तु B1 D1 इति ED B for Bangalore B1 इति EB और AB AB आम् आचार्य तत्र उपरि गजः एव गजः खलु दीपः ओहो सैनिकः दोषः जातः सैनिकः सैनिकः यस् दीपः अश्वः करणीयः आसीत् दीपः भवान् न पश्यति वा आम् आन्ध्रे निवृत्तदोषः भवान् आसीत् A6 आसीत् रे अश्वः A6 शृणोतु मम कार्यः अस्ति वा शीघ्रं चलतु सैनिकं चन्तव्यम् अवश्यम् अरे भो अचिरं वद आमां वदामि F2 किम् F2 पूर्वमेव अस्ति F2 तत्र सैनिकः अस्ति हा शीघ्रं वदतु F4 करोतु F4 F4 विघ्नेश गजः परन्तु न गजः तत् उक्तः खलु न चलनीयः उक्तः एवं न भवति एवमेव एव चलितप्रमाणम् अहं वारद्वयं स्वयमेव कर्तुं शक्नोमि यदा ते इच्छन्ति एकदा कृतं
अरे मन्त्री रक्षितः। वदतु वदतु मन्थनः। अस्तु सैनिकः एव। करोतु स्वीकरोतु तम् आं स्वीकृतं। पदार्थम्। आम् आचार्य अश्वः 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 अश्वस्य कृते अस्ति यो सम्यक् स्थानमस्ति। सम्यक्। दीपः वदतु। आम् आम् ओ शीघ्रं कदाचित् अनुकरणमपि सौकर्याय एव भवति। ये अन्यस्य दलस्य जनाः वदन्ति तदेव कदाचित् दीपः सम्यक् दृष्ट्वा मन्त्री मन्त्री शीघ्रं शीघ्रं वदतु भो, किमपि यदि आयाति मनसि। अश्वः अश्वः विपाश अश्वः सम्यक् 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 बहु सुन्दरं। चलयतु। सम्यक् ओहो। सम्यक् विघ्नेश आसीत्। मन्त्री मन्त्री इदानीम् अश्वः ओहो B8 ओहो असम्यक् चालितम्। किं D8? आचार्य पश्यतु तत्र अश्वः आगताः, तस्य खादनीयम्। सैनिकः भवितुमर्हति तत्र। आचार्याः वयं हन्तुमिच्छामः अधुना। आम् खादितुं सैनिकः शक्नुवन्ति। दृश्यते। आतङ्कः गजः गजः। ओ, सम्यक्। सम्यक्। मन्थनः पश्यतु शीघ्रम्। ओ पदातिः सैनिकः। अरे अस्तु सैनिक अस्य सैनिकः अस्ति रे, सम्यक् स्थानमस्ति। A6 विघ्नेश पश्यतु एकवारं, पश्यतु आम्, आम्, किं आम्, आम्। स्वीकर्तुं। बी बी A6 A for apple। विघ्नेश आम् आम् आं पश्यामि। अस्माकम् एकः सैनिकः सुरक्षितः अश्वः। नास्ति मन्थनः। अश्वः सम्यक्। ओ वदतु साक्षात्। एतदेव इष्टं वा शीघ्रं आन्द्रे? वदतु इदानीं। आन्द्रे? आम्, एतदेव आम्, इष्टं वा? सत्यं सत्यम्। इदानीम् अस्माकम् आक्रमणं ओ भवेत्। दीपः। समयः एव नास्ति रे। आम् नृपं चीटु करोतु। आम्। आचार्य पश्यतु एकवारं। हन्तुं शक्नुमः। हन्तुं शक्नुमः। अस्तु आम् क्रीडामः। आम् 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 तत् करोमि इदानीम्। अन्यथा तु समयः। Queen takes F1 आम् विघ्नेश यद्यपि समयः गतः। किञ्चित् वदतु। शीघ्रं चेत् मन्त्री मन्त्री अभिषेकः वदतु किमपि। गजः E3 गजः E3 आचार्य किञ्चिदेव वदतु। सैनिकः सैनिक गजः 3 अस्तु। गजः E3 उक्तं यार् मन्थन। ओ न श्रुतं। सम्यक्। महोदय विघ्नेश मम वा? आम् अहं राजा, क्रीडामि, राजा। अन्यथा तु आम् सैनिकः नहीं H4 F5 आचार्य किञ्चित् वदतु। शीघ्रं। अस्तु अश्वः अस्तु यदि एकः क्षणः अवशिष्टः स्यात् तर्हि स्वयमेव करिष्यामि। गजः E2 गजः E2 विघ्नेश क्रीडतु। अश्वः। जितः वयं जिताः। अस्तु वयं कालेन जिताः परम्। तथापि बहु सम्यक् आसीत्। आम् तदेव मया उक्तं, ससमयमेव जेष्यामः, यतोहि आन्द्रेयं पराजेतुं न अर्हः। एनालिसिस् संस्कृतेन व्याख्यैव वक्तुं शक्यते न वा? विश्लेषणं तत्र सम्मानं प्रायः अस्ति अन्ते। अस्तु
अस्तु तर्हि अहं भवद्भिः सह क्रीडित्वा बाल्यं किञ्चित् स्मृतवान् किञ्चित् अनभिज्ञः सन् दुःखमपि अनुभवामि भवतां सर्वेषाम् अभिनन्दनं पुनः मिलिष्यामः धन्यवादः दर्शकानां कृते एकवारं किमपि वदतु नमो नमः नमो नमः आचार्याः एकवारं यदि दर्शकानां कृते वदन्ति सन्ति वा आचार्याः अस्मि दर्शकानां कृते एकवारम् अत्र अद्य ये वाक्यैकं किञ्चित् वस्तुतः संस्कृतेन अपि संस्कृतज्ञाः इमां क्रीडां संस्कृतसम्भाषणपुरस्सरं क्रीडितुं इयं क्रीडा शक्यते इति सर्वैः युवभिः संस्कृतज्ञैः प्रमाणितमस्ति महान् आनन्दः भवति यदा अत्र लीनः भवति सः जनः आनन्दं परमानन्दं च लभते आनन्दमयकूटे विहरिष्यति इत्यत्र नास्ति सन्देहः धन्यवादः नमामि आचार्याः भवन्तः आगत्य अस्मान् उपकृतवन्तः अरे अहं किञ्चित् ज्ञातवान् इति किञ्चित् न ज्ञातवान् इति इतोपि ज्ञातव्यमिति बहवः भावशबलता अस्ति परन्तु महोदयः अश्वं गजेन हतवान् इति एवं गजेन अस्तु धन्यवादः पुनश्च सर्वेषां कृते आन्द्रे महोदयः दीपज्योति महोदयः विघ्नेश महोदयः आचार्यः अभिषेक महोदयः विपाशा च सर्वे अपि अत्र आगताः सर्वेषां कृते धन्यवादः एकम् अहं वक्तुम् इच्छामि आं महोदय आचार्यः वदतु विपाशा विघ्नेशः दीपज्योतिः एते त्रयः अपि अधुना चवैतुहि इति पटलस्य अध्यक्षाः गणाध्यक्षाः सन्ति सर्वेपि कार्यक्रमाः ये भवन्तः पश्यन्ति तत्र चवैतुहि पटले तेषु सर्वेषु अपि कार्यक्रमेषु एतेषां त्रयाणां तत्र महान् अवदानमस्ति अतः अहमपि कृतज्ञः अस्मि एतेषां त्रयाणामपि तर्हि एतेभ्यः त्रयेभ्यः अन्येभ्यः ये अपि आगताः सर्वेभ्यो धन्यवादाः पुनः पुनः सर्वे अपि संस्कृतं वदन्तु संस्कृतम् आचरन्तु इति अहं संस्कृतेन क्रीडन्तु एकैकम् अहं सर्वान् निवेदयामि एकनिमेषात् पूर्वमेव नाम कियतिचित् काले एकैकम् अथवा वाक्यद्वयं वदन्तु दर्शकानां कृते अस्य कार्यक्रमस्य नाम प्रायः बुद्धिर्यस्य बलं तस्य इति आसीत् अन्ततो गत्वा समयो यस्य बलं तस्य इति जातम् अतः ससमयं सम्यक् कार्यं कुर्वन्तु सर्वे समये गते न किमपि भवितुमर्हति यथा सर्वैः अत्र आनन्दः अनुभूतः तथैव अहमपि तत्र आगत्य आनन्दम् अनुभवामि अस्मै च आनन्दानुभवाय भवन्तोऽपि तत्र प्रार्थ्यन्ते अत्र आगन्तुं नमस्काराः विघ्नेशः आम् यथा नाम मयापि आनन्दः अनुभूयते यतोहि अस्माभिः नूतनं किमपि आचरिष्यते यत् संस्कृतजगति एतावत् कालं नासीत् तादृशं किमपि अस्माभिः अधुना आचर्यते इति अहमपि मुदितोऽस्मि आन्द्रे महोदयः रूसदेशतः वक्तुम् इच्छामि भारतदेशस्य एकं रत्नमस्ति इयं क्रीडा चतुरङ्गम् अन्यत् रत्नमस्ति संस्कृतभाषा अद्यतयोः रत्नयोः संयोगः जातः सम्यक् चिन्तनं बहु सुन्दरं विपाशा अस्माकं यः गणः अस्ति सः संस्कृतप्रेमी अपि अस्ति तुर्कप्रेमी अपि अस्ति अतः तयोः कथं मेलनं भवेत् दिशायाम् अस्माभिः अयं प्रयासः कृतः अस्ति अहम् आशां करोमि यत् सर्वेभ्यः अयं रोचते एव अग्रेपि वयम् अनेके कार्यक्रमाः आनेष्यामः अतः सर्वे एव तत्र संस्कृतप्रेमिणः भवन्तु पुनश्च संस्कृतेन एव सम्भाषणं कुर्वन्तु यत् याः अपि त्रुटयः भवद्भिः दृष्टाः ताः अस्मान् सूचयन्तु
तेन वयम् अग्रिमे पर्याये इतोपि सुन्दररूपेण कार्यक्रमं नूनमेव अस्माभिः परिष्कारः कर्तव्यः वयं जानीमः। और आप लोग में से बहुत लोग ऐसे होंगे जो शायद नहीं भी समझ रहे थे तो भी देख रहे थे, बहुत बहुत धन्यवाद। और अचिरम् एव भवन्तः अपि संस्कृतं पठन्तु, संस्कृतं वदन्तु। यदि काचिदपि समस्या प्रतीयते तर्हि अस्माकं पटलः वर्तते चवैतुः इत्यत्र भवन्तः आत्मनः तत्र ID इति योजयतु। अस्माभिः सह यत्किमपि यदि भवन्तः वक्तुम् इत्यादिकम् इच्छन्ति चेत् तर्हि आगच्छन्तु, भवतां सर्वेषां स्वागतम्। इतोपि वक्तुम् इच्छामि यत् अहं चवैतुः पक्षतः मन्थनाय धन्यवादं दातुम् इच्छामि, यतः अस्मिन् संस्कृतसप्ताहे अस्माकं कियती व्यस्तता आसीत्, आदिनम् अस्माकं तस्यैव चिन्तनम् आसीत्, परन्तु अस्मै कार्यक्रमाय एकवारमपि अस्माभिः न चिन्तितं, यतः अयं कार्यक्रमः मन्थनाय अस्माभिः अर्पितं, यत् भवान् एव पश्यतु किं करणीयमस्ति, के आहूतव्याः इति सर्वम् एव सः दृष्टवान्, अतः धन्यवादः। धन्यवादाः भवत्याः कृते अपि, सर्वेषामपि कृते धन्यवादाः। एकवारं शान्तिमन्त्रेण अत्र समाप्तिं कुर्मः। अतः विघ्नेशं निवेदयामि शान्तिमन्त्रं गीयत। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। जयतु संस्कृतं, जयतु भारतम्, जयतु विश्वम्। जयतु।